सादर जय जिनेन्द्र। महावीर अष्टकम न्यू रचयिता आचार्य श्री महाप्रज्ञ जी। श्लोक नंबर 3। इदं शस्त्रं भीतिं जनयति जनानामधि मनः। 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 इदं सैन्यं दैन्यं जनयति समाजे प्रतिपदम्। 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 विदेहे देहस्य स्थितिरभयमाप्नोति सहजम्। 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 महावीरो धीरः स्फुरतु मम चित्ते प्रतिपलम्। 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 संपूर्ण श्लोक। इदं शस्त्रं भीतिं जनयति जनानामधि मनः। इदं सैन्यं दैन्यं जनयति समाजे प्रतिपदम्। विदेहे देहस्य स्थितिरभयमाप्नोति सहजम्। महावीरो धीरः स्फुरतु मम चित्ते प्रतिपलम्। इदं शस्त्रं भीतिं जनयति जनानामधि मनः। इदं सैन्यं दैन्यं जनयति समाजे प्रतिपदम्। विदेहे देहस्य स्थितिरभयमाप्नोति सहजम्। महावीरो धीरः स्फुरतु मम चित्ते प्रतिपलम्। इदं शस्त्रं भीतिं जनयति जनानामधि मनः। इदं सैन्यं दैन्यं जनयति समाजे प्रतिपदम्। विदेहे देहस्य स्थितिरभयमाप्नोति सहजम्। महावीरो धीरः स्फुरतु मम चित्ते प्रतिपलम्। इदं शस्त्रं भीतिं जनयति जनानामधि मनः। इदं सैन्यं दैन्यं जनयति समाजे प्रतिपदम्। विदेहे देहस्य स्थितिरभयमाप्नोति सहजम्। महावीरो धीरः
स्फुरतु मम चित्ते प्रतिपलम् इदं शास्त्रं भीतिं जनयति जनानामधिमनः इदं सैन्यं दैन्यं जनयति समाजे प्रतिपदम् विदेहे देहस्य स्थितिरभयमाप्नोति सहजम् महावीरो धीरः स्फुरतु मम चित्ते प्रतिपलम् इदं शास्त्रं भीतिं जनयति जनानामधिमनः इदं सैन्यं दैन्यं जनयति समाजे प्रतिपदम् विदेहे देहस्य स्थितिरभयमाप्नोति सहजम् महावीरो धीरः स्फुरतु मम चित्ते प्रतिपलम् महावीरो धीरः स्फुरतु मम चित्ते प्रतिपलम् ओम अर्हम्